पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः
पुनस्त्वादित्या रुद्रा वसवः समिन्धताम् पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वम् तनुवो वर्धयस्व सत्याः सन्तु यजमानस्य कामाः